ओम श्री गणेशाय नमः। अस्य श्री रामरक्षा स्तोत्र मंत्रस्य बुधकौशिक ऋषि श्री सीतारामचंद्रो देवता अनुष्टपुचंदः सीताशक्तिः श्रीमद्हनुमानकीलकम् श्री सीतारामचंद्र प्रीत्यर्थे जपे विनियोगः। अत ध्यानं ध्यायेदाजानुबाहुं घृतशर्गनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढसीता मुखकमलविलोचनं नीरदाभं नानालङ्कारदीप्तं दधतमूर्जटामण्डनं रामचन्द्रम् इति ध्यानम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजेवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितम् सासीतून धनुर्बाण पाणिं नक्तं चरान्तकम् स्वलीलया जगत्त्रातुं माविर्भूतमजं विभुम् रामरक्षां पठेत् प्राज्ञः पापघ्निः सर्वकामदां शिरो मे राघव पातु भालं दशरात्मजः कौसल्येयो द्रष्पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मखत्राता मुखं सौमित्रवत्सलः जीवां विद्यानिधि पातु कण्ठं भरतवन्दितः स्कन्धो दिव्यायुध पातु भुजो भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं जामदमुदजित मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिः पातु शक्तिनी हनुमत्प्रभु क्रूरभुत्तमः पातु रक्षः कुलविनाशकृत जानुनी सेतुकृत् पातु जङ्घे दशमुखान्तकः पादौ विभीषण श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षां यः स्मृति पठे स चिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्यं चारिणश्छद्मचारिणः न दृष्टमपि शक्तास्ते रक्षितं रामनाभविम् रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापे भुक्तिं विक्तिं च विन्दति जगज्जेत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताख्य सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हर तथा लिखितवान् प्रातः प्रबुद्धो बुद्धकौशिकः आरामकल्पवृक्षाणां विरामः सकलापदाम् अभिराम स्त्रीलोकानां राम श्रीमानसः प्रभु तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो
चिरकृष्णाजिनाम्बरो फलमूलशिनो दान्तो तापस्सो प्रमझारिणो पुत्रो दशरस्थित्यो भ्रातरो रामलक्ष्मणो शरणो सर्वसत्त्वानां श्रेष्ठो सर्वधनुष्मतां रक्षः कुलनिहन्तारो त्रायेतां नो रघुत्तमो आत्तसज्जघनुषा विश्वस्पृशा वक्षया शुभनिषङ्गं सङ्गिनो रक्षणाय मम रामलक्षणा व्यग्रतापति सदैव गच्छताम् सन्नद्धः कविचिखड्गी चापबाणधरो युवा गच्छन् मनोरथोऽस्माकं रामः पातु स लक्ष्मणः रामो दाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रेमयपराक्रमः इत्येतानि जपन्नित्य मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वादलश्यामं वदमाक्षं पितरवाससं स्तुवन्ति नामभिर्दिव्य न ते संसारिणो नर रामं लक्ष्मणं पूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्वणं गुणनिधं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथनयं श्यामलं शान्तमूर्तिं वन्दे लोकभीरां रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सखा रामचन्द्र सर्वस्वं मे रामचन्द्रो दयालु नानं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यस्वरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमत्तां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजतं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं
भूयो भूयो नमाम्यहम्। भर्जनं भवजीजानम् अर्जनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम्। रामो राजमणिः सदा विजयते रामं रमेशं भजे। रामेणाभिहता निशाचरचमू रामाय तस्मै नमः। रामानास्ति परायणं परतरम् रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे भो राम मामुद्र। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्रीबुधकौशिकविरचितं श्रीरामरक्षास्तोत्रम् सम्पूर्णम्।